पृष्ठे विनायकं प्रदशुभदे भारते शंकरदिष्टेन सर्वदा वायु सर्वदा निर्माणानाला परिवदास्तिष्ठं सर्वेष्वं निर्वाणितदा यदास्थानं तिष्ठन्तु मां रक्षन्तु यजमानस्य दागुम्बानां रक्षन्तु अग्निर्मे वाचिषति दालिङ्गमङ्गानि संदृश्य ओम अग्निर्मे वाचिषदा वाकुदे मयि अहमृते ब्रह्मणि वायुर्मे प्राणेशदा प्राणोदय मयि अहमृते ब्रह्मणि सूर्यमे शिक्षिता शिक्षोदय मयि अहमृते ब्रह्मणि चन्द्रमा मणिषदा नवोदय मयि अहमृते ब्रह्मणि आरोमेश्वरे सदा शोद्रवोदय मयि अहमृते ब्रह्मणि शिवमेश्वरे सदा शोद्रवोदय मयि अहमृते ब्रह्मणि पृथ्वी में शरीर सदा शरीर गुणोदय मयि अहमृते ब्रह्मणि शिवमेश्वरे सदा मुनियोदय मयि अहमृते ब्रह्मणि ओम अर्चन्यो में मूर्ति सदा मूर्तावदय मयि अहमृते ब्रह्मणि पुनर्मात्मा पुनरायात्मा आत्मनिष्ठा उदय मयि अहमृते ब्रह्मणि पुनर्मात्मा पुनरायागात् गुण प्राण पुनरागुतमागात् वैश्वानरो रश्मिभिर्वावृतानां दस्तिष्ठदुर्दस्य गोपायति यथा लिङ्गमङ्गाणधर्मस्यादेन गन्धधूपदीप नैवेद्यैः ताम्बूलैरभ्यर्च्यात्मानृत्याराधयेत् आराधितो मनुष्यैस्त्वां दैर्देवासुरादिभिः आराधयां भक्त्यात्वा मां गुरुवान् महेश्वर आत्मा बन्धवरेश्वरैः सागिर्वद्भिः पदाजिरेर्वणोदयरायाय नमाव्यायरोमिषानमावायामित्यावाक्य मण्डलान्तर्गतं निर्मणिं भाजमानपूजं चण्डीतं चिन्तयेमनिदासुदेविदं शङ्करस्य चरिता कथामृतं चन्द्रशेखरगुणानुकीर्तनं नीलकण्ठ तपपादसेवनं सम्भवन्तु मम जन्मजन्मे स्वामिं सर्वजगन्नाथ यावत् पूजावधानकं तावत् पुंकृतिभावेन लिङ्गेऽस्मिन् सन्निधिं गुरुवाहितो भव स्थापितो भव मम अभिमुखो भव स्थिरासनं यजमानस्य अभिमुखो भव स्थिरासनं गुरुतदङ्गः कलशाराधनं करिष्ये कलशं गन्धा पुष्पाक्षतैरभ्यर्च्य कलशयोगे विष्णुकण्ठे हृदयस्नाशतः मूले हृदयस्तो ब्रह्म मध्ये मातृगणास्मदाः वृक्षोदगणाः सर्वे सप्तदीपावसुन्दरा ऋग्वेदोऽथ यजुर्वेदसामवेदो धर्मणां येषेदा सर्वे कलशां समाश्रिताः कलशे एषदा परिचिते उक्थैर्यज्ञेषु वर्धतया भोगायदं सर्वं विश्व ओमापोगायदं सर्वं विश्वभूतानि अपो प्राणवापो पशवापो नमापो अमृतमापो स्मराणापो विराणापो स्मराणापो शन्नागुष्यापो ज्योतिगुष्यापो योगुष्यापो सत्यमापो सर्वा देवता आपो भूतभुवस्वरापो विज्ञेयमणिदेव गोदावरीस्मिन् कावेरी जलेस्मिन् सन्निधिं गुरु कावेरी तुङ्गभद्रा लक्ष्मीविज्ञानगोदमी भागीरथी विख्याता पञ्चगङ्गापरितुला आयां श्री सांगतपरिवार उमामहेश्वरस्वामी देवता अभिषेचनार्थं दुर्दक्षकारकः कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य पुष्पाक्षतां गृहीत्वा ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतातो रत्योर्मृत्यामित्यावाहं मृत्योदाताय नमो नमः आसनं दर्पयामि भवे भवेन पादयोः पाद्यं दर्पयामि यदि भवे भवस्वामस्तयोर्जं दर्पयामि भवद्भवाय मां केशुद्धाजमनीयं तव वामदेवाय नमः भवेद्मयो भवेत् नमः शङ्कराय नमः महेश्वराय नमः शिवाय उदराय वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थं क्षतां समर्पयामि श्रेष्ठाय नमः वेदं समर्पयामि रुद्राय नमः आवरणं समर्पयामि कालाय नमः गन्धां धारयामि कलविकरणाय नमः धवलाक्षतां समर्पयामि कलविकरणाय नमः त्रिपुरं समर्पयामि पुष्पाणि समर्पयामि बलाय नमः धूपमाग्रापयामि बलाय नमः धूपम् आघ्रापयामि ओम बलाय नमः धूपमाघ्रापयामि बलप्रवधनाय नमः साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धासुनीयं समर्पयामि नैवेद्यं भूर्भुवस्वः उमामहेश्वरस्वामी नमो नमः उमामहेश्वरस्वामी नमो नमः नमस्कारः शुष्कफलानि निवेदनाय स्वाहा वाणाय स्वाहा ध्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा मन्नाय स्वाहा ध्येनते शुद्धासुनीयं समर्पयामि ओम मनाय नमः ताम्बूलम्
मनोन्मयताम्बूलार्थं शिलान्तपत्रयं गोरेभ्यः राजन्द्रजयामि अनन्तरं शुद्धादवनीयं समर्पयामि तद्विषग्निमादिग्नोदविरोधयात्मनोष्णव्यामि ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्मादिपतिर्महाशिवमेव सदाशिवमात्मविषमस्कारान् समर्पयामि अनेन महान्यासपारायणेन भगवान् सर्वात्मका सर्वश्रीपरमेश्वर सुब्रह्मण्य श्रीपरमेश्वरार्पणमस्तु महान्यासपारायणानन्तरं सविरुद्रपाराभिषेक सर्पसूक्तपाः अभिषेचनां करिष्ये विधर्मस्तेस्तु भगवः यास्ते दास्त्रगुणेदयोन्यमस्मिन्नबन्धुताः उत्तरदा चण्डीश्वराय नमः गिरिर्माल्यं विसर्ज्य सद्यो जातमर्पयामि इत्यावाहयामि सद्यो जाताय वै नमो नमः सन्दर्पयामि भवे भवेन पादयोः पाद्यं समर्पयामि अति भवे भवस्वां हस्तयोः अर्घ्यं समर्पयामि भवद्भवाय नमः केशुद्धात्मनीयं समर्पयामि वामदेवाय नमः अथ पञ्चामृतस्नानमहं करिष्ये ॐ वामदेवाय नमः पञ्चामृतस्नानम् ओम आप्यायस्तु समेतुते विश्वतः सोमवृष्णियं भवाभायस्य संगते ओम सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवेनादि भवे भवस्वमः भवोद्भवाय नमः वामदेवाय नमः ओम उमामहेश्वरस्वामिने नमो नमः इति क्षीरेण स्नपयामि ओम दधिग्रावन्नो विष्णोरश्वस्यवादिनः सुराभिनो मुखाकरत्प्रणः योगुं शतारिषद् ओम वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः श्रीमहेश्वरस्वामिने नमो नमः इति दध्ना स्नपयामि ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वस्विदोत्पुरात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीसाङ्गसपिर्वारावमघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वजर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीसाङ्गसपिर्वार उमामहेश्वरस्वामिने नमो नमः आज्येन स्नानं समर्पयामि ओम मधुमातादायिते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधेः मधुरक्तमुदोषधि मधुमत्पार्थ्यमुरजः मधुद्योरस्वनः पिता मधुमार्णो वरस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः श्रीसाङ्गसपरिवारः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः इति मधुना स्तवयामि ओम स्वादुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय स्वावीतनाम्ने स्वादुमित्राय वरुणाय वायवे बृहस्पतये मधुमामुमदाभ्यः श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः इति शर्करया स्नानं समर्पयामि ओम पुष्पावदेः प्रसोपदेः परिणीलफलाकुता अश्वाय वसतित्वरे विरुधः पारैष्णवः श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः पुष्पोदकस्नानं समर्पयामि श्रीयुतस्य कृष्णस्य छन्दः अघोर ऋषिः संकृष्णमूर्तिः स्वरूपो यो सामादित्यः परमपुरुषः सहिषरुद्रादेवता अग्निकृतशरमायाम् इष्टकायागुं शतरुद्रीय वियजने विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रदेवतायिकागायत्रे चन्द्रादिश्रवणश्रवणश्रवणदे सत्तानुष्ठोद्वेदगत्यो परमेश्वरसपरिवार उमामहेश्वरस्वामिदेवता प्रीत्यर्थे अभिषेचने विनियोगः नमः अग्निहोत्रात्मनिष्ठाभ्यः नमः यो भवेदजगुणमादात्मदर्शनेभ्यः नमः नमः मध्यमाभ्यां नमस्काराय नमोदात्मनामिकाभिमशं ज्योतिष्ठमात्मनिष्ठिकाभिनवकर्पुष्टाभ्यां हृदयाय मामयो भवेदजगुणमादात्मविजय स्वानमशिकायद्रास्यात्मनिकाय विरमयस्नाय नन्दात्मयोजानमशिवज्योतिष्ठमात्मने नेत्रत्रयाय विशुभराजवक्रताग्नेस्नाय भूर्भुवस्वामिध्यान ओम आवादारणोत्तरान् ब्रह्माण्डमाविस्फुरत् ज्योतिस्मालिकलिङ्गं विरसत्पूर्णेन्दुवान्दामदैः अस्तोगान्तलोकमीशमनिशं रुद्राणुवागाञ्जवन्ध्यायिनीं सुधीर्तैर्जमिप्रवीज्येशं ब्रह्माण्डव्याप्तदेहा वसुदेवरजा भासमानभुजङ्गीः कण्ठे कालाकवर्ताः कदलीश्रीकालाशिनवोदण्डास्ताः द्वेक्षा रुद्राञ्जपूजा प्रणतभयाः शाम्भवामूर्तिवेदाः रुद्राः श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ओम शञ्जमे महेशमे प्रज्ञमे कामशमे कामशमे सोमनशमे वदनशमे श्रेयशमे वस्यशमे जशमे भगशमे धरणशमे दाजमे दाजमे क्षेमशमे दर्शमे विश्वञ्जमे महाशमे तमिशमे ज्ञातञ्जमे पुरुषमे पुरुषमे सीरञ्जमे दयशमे अर्धञ्जमे अमृतञ्जमे क्षमञ्जमे नामयञ्जमे जीवादुष्मे दीर्घायुञ्जमे निरञ्जमे अभयञ्जमे सुगञ्जमे जयञ्जमे सुचाञ्जमे सुधरञ्जमे शिवाय गुरवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रण्यवोदयशवे नमः नमस्ते स्वर्मणे बाहुभ्यामुदये नमः यादेशश्रुतमाश्रम भगवते धनुः शिवाशरव्या यादवदया नवरुद्रमणय यादे रुद्रशिवादनूरघोरा बाबुकाशिनी तया न सुनवाशन्तमया गिरिशन्दाभिराकृषीः रामशङ्करिहन्दास्ते विवर्षस्तवे शिवाङ्गिर्तदाङ्कुर्मायुं देपुरुषं जगत् शिवेनवतिसात्वागिरिशाच्छावदामसि यथा न सर्वं जगदेक्ष्मपुं सुमनासदु अध्यवोजरदेवक्ता प्रथमो देव्यभिषगो हयेगुशद्रवाः निम्भयन् सर्वाः शयादधान्यः अतो यस्ताम्रो नतो घस्मङ्गलः
एचैमागो रुद्राविलो दिक्षुषदासासयो वेशागो हेडयीमहे असोव्यो सर्पदरीनग्रीवो विलोहितः उदयनं गोपालदर्शनदर्शनदः हरियः उदयनं विश्वाभूतान्तदृष्टोन्नयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडशे अथो ये अस्विद्वानो हन्तेभ्यो नमः प्रमुञ्चधन्वनः समभयोरार्तयोर्जियां याश्रय सैषवपराधाभगवोप अवदत्य धर्मस्त्वगुं सहस्राक्षिषदे शुदे निषेधिल्याणां मुखाशोणस्मना भव विज्यन्धनुकवर्दिनो विशल्यो बाणभागुमुदा अनेशिन्नस्येषवागुडस्यजङ्गतिः यादेः धर्मीविष्णास्ते भगवते धनुः तयास्मान् विष्णुतस्मै क्ष्मया परिभूय नमस्ते अस्मायुधायानाथाय विष्णवे उभाभ्याम् उदरे नमो बाहुभ्यां धन्वने परिदे धन्वनो इन्द्रस्मानुनक्तुविष्कृतः अधोषदिस्तवारे स्मृतेहितं नमस्ते सुभगन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्ये दिशां ज्योतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सत्पिञ्जराय दिशिमते मधीनां पतये नमो नमो बकुलजाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवेदिने विष्णानां पतये नमो नमो भवस्येत्य जगदां पतये नमो नमो रुद्राय तदाग्ने क्षेत्राणां पतये नमो नमः सूलाय हन्त्याय वनानां पतये नमो नमो रोहिताय सवतये वृक्षाणां पतये नमो नमो वन्द्रणे वाणिजाय वृक्षाणां पतये नमो नमो भुवन्तये वायुवस्वलाय दीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णगीताय धावतेत्परां पतये नमः नमः सहमानाय निर्यादिनां पतये नमो नमः कौगाय जिङ्गिने स्मिनानां पतये नमो नमो निशङ्गिनैषणेतस्कराणां पतये नमो नमो वञ्चदेवञ्जरेसायुणां पतये नमो नमो निजर्वे वृजायारण्यानां पतये नमो नमः सुगायुषो जिघागं मृभ्यं तदां पतये नमो नमो जिमद्वारञ्जरचक्रवृन्दानां पतये नमो नमः कृष्णेजने गिरिजराय वृन्दानां पतये नमो नमः ईशोद्योगनराजभ्यः श्रवो नमो नमः आदन्मानेभ्यः प्रतिदानेभ्यः श्रवो नमो नमः आयुच्छद्भ्यो जनेभ्यः श्रवो नमो नमः अस्यभ्यो विद्यभ्यः श्रवो नमो नमः आसीनेभ्यः शयानेभ्यः श्रवो नमो नमः सुभद्भ्यो जागृभ्यः श्रवो नमो नमः स्थितभ्यो धावद्भ्यः श्रवो नमो नमः स्वभाभ्यः स्वभापतिभ्यः श्रवो नमो नमः अश्वेभ्यो अश्वपतिभ्यः श्रवो नमः महाव्याधिनीभ्यो विधिन्देभ्यः श्रवो नमो नमः वनाभ्यः सर्वादिभ्यः श्रवो नमो नमः वृक्षेभ्यो वृद्धवदिभ्यः श्रवो नमो नमो वरादेभ्यो वरादवदिभ्यः श्रवो नमो नमः गणेभ्यो गणपतिभ्यः श्रवो नमो नमो विरूपेभ्यो स्वरूपेभ्यः श्रवो नमो नमः महद्भ्यः अक्षुल्लकेभ्यः श्रवो नमो नमो हृदेभ्यः श्रवो नमो नमो हृदेभ्यो रथवदिभ्यः श्रवो नमो नमः सेनाभ्यः सेनानिभ्यः श्रवो नमो नमः शत्रुभ्यः संग्रहीतुभ्यः श्रवो नमो नमः सक्षभ्यः नगादेभ्यः श्रवो नमो नमः कुलादेभ्यः कर्मादेभ्यः श्रवो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यः श्रवो नमो नमः ईशगुरुभ्यो धन्वगुरुभ्यः श्रवो नमो नमो मृगैभ्यः श्वनिभ्यः श्रवो नमो नमः श्वभ्यः श्वपदिभ्यः श्रवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीविष्टाय च नमो मीलिष्टमाय च यशोमते च नमो ह्रस्वाय च वामनाय च नमो भरते च वरशेयते च नमो वृद्धाय च संवर्धने च नमो अग्रियाय च प्रथमाय च नमः आशवेशाजिराय च नमः शीघ्रियाय च श्रीभ्याय च नमो ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च प्रयाय च नमो मध्यमाय च वल्भाय च नमो दिगण्याय च बुद्धियाय च नमः स्वभ्याय च जर्याय च नमो याम्याय च क्षेम्याय च नमो वर्याय च गल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिष्ठवाय च नमः आशुषेणाय च अश्वधाय च नमः शूराय च अवभिन्दते च नमो वर्मिने च दूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रपुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रीमते च नमः श्रीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च धन्वने च नमः स्तुत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च रस्याय च नमो नाद्याय च विशुद्धाय च नमः कूप्याय च वट्याय च नमो वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च कप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः श्रृंगाय च वशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शिङ्गराय च वयस्कराय च नमः शिवाय च शिवधराय च नमः स्नीत्याय च गूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आदार्याय च आराध्याय च नमः शुष्म्याय च भेन्याय च नमः स्निगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवध्याय च नमः किगुंशलाय च क्षेनाय च नमः कवर्दिने च वरस्तये च नमो गोष्ठ्याय च गृह्याय च नमः सर्प्याय च गेत्याय च नमः काट्याय च वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पावुसभ्याय च रजस्याय च नमः शुष्याय च हत्याय च नमो लोक्याय च लप्याय च नमः ऊर्व्याय च दूर्म्याय च नमः कन्याय च पर्णजद्याय च नमो पपुरमाणाय च विघ्नते च नमः आख्यते च प्रख्यते च नमो किरिकेभ्यो देवानागो हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्येभ्यो
नमामि रतेभ्यो नमामि योत्केभ्यः द्रापे अन्धरस्त्वय दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो येषां किञ्चनां मुदो या ते रुद्रशिवातनूरघोरा पापकतनूः शिवा विश्वाः वेदिते शिवारुद्रस्य भेषजे दयानो नृजीवसे मागुरुद्राय रवसे कपर्दिने क्षेत्वीराय प्रभरामहे मतिं निधानश्मसद्विपदे चतुष्पदे विश्वं मुष्टं ग्रामे अस्मिन् अनादुरं मृडानोर्द्रोतनो मैस्पदे क्षेत्वीराय नमसा विधेमते यच्छञ्जयो शमुराय जय पिता ददश्याम तव रुद्र प्रणीतो मानो महान्दोतमानोर्भगमानोक्षन्दोतमानोक्षदं मानो देवपितरमोदमादरं प्रियामानस्नवोदयदिशः मानस्वोगेदन ये माना आयुष्मानो गोष्मानो अश्वेशरीरिषः वीरामानो रुद्रभामितोदीरविष्णुधर्मसाविधेमते आरात्ये गोप्नोदपूर्यज्ञे चेद्वीराग्निमस्मेदेस्तु रक्षाजनोदिजदैवप्लुविदाजन शर्म इत्यद्विग्रहः स्वैश्वरङ्गतदैवान् मृगण्डरीमोपात्मोग्रं दारिद्र्यग्रस्तानोन्यन्ते अस्मिन्नेकोन्दुसेनाः परिणोरुद्रस्य दुर्णद्वयतेजस्य दुर्भद्रगायोः अवस्थिरामगवद्यसनुष्वमि भस्वगायतनयायुणया नीरष्टामशिवतमशिवोणस्मना भव परमे वृक्षाय दन्निधाय वृत्तिमसान आचरविनागम्बिप्रदागैः विकृतिदोहि नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोन्यमस्मनेकोबन्धुताः सहस्राणि सहस्रधा वा ओस्म हेतयः आसामीशान भगवो पराचीनमुखाकृति सहस्राणि सहस्रशे रुद्रादिभूम्याः येषामुदस्मयोजने वधन्वानर्मसि अस्मै मात्यन्दवेन्दरिक्षे भवादि नीलग्रीवाश्रीकण्ठा आशर्वादक्षणाचलाः नीलग्रीवाश्रीकण्ठादिभगुरुद्रावपश्चिताः ये वृक्षेन्द्रा नीलग्रीवा विलोहिताः ये भूतानामधिपदयोविषिकालकवर्तिनः येन्नेषु विद्यन्ति पात्रेषु पदोजनानु ये पधामदक्षे लवृदायविदः ये वृक्षेन्द्रा नीलग्रीवा विलोहिताः ये भूतानामधिपदयोविषिकालकवर्तिनः येन्नेषु विद्यन्ति पात्रेषु पदोजनानु ये पधामदक्षे लवृदायविदः ये तीर्थानि प्रसदन्तुरावन्तमशङ्गिनः य एतावन्दर्शभूयावन्दर्शविशोद्रागदस्ते तेषां दासयोजने वधन्मानर्मसि नमोर्द्रेभ्यो ये पृथिव्यां ये इन्द्रिक्षे ये दिव्येषाम् अन्नं वादो वृषमेषवस्तेभ्यो दशप्राचेर्य दक्षिणा दशप्रदेशेर्दयोदिशेर्दयोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्णोरिष्णोद्वेषितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वागमयो बन्धनानुत्योर्मुक्षीयमामृतात् योर्द्रोग्नौ योऽब्जियवोषधीषु योर्द्रो विश्वाभुवनाद्वेष तस्मै रुद्राय नमोऽस्तु एते सहस्रमिदं भाषामृत्योमर्त्यायन्तवे तान् यज्ञस्य माया सर्वान् विजामहे मृत्यवे स्वाहा प्राणानां गन्धेरसरुद्रोमाविशान्तकः तेनान्नेनाभ्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो यजमानस्य सर्वापमृत्युर्नश्यतु आयुर्वर्धतां दीर्घमायुः ॐ चञ्चमे महेशमे प्रियञ्चमे अनुकामश्मे कामश्मे दोमयश्मे अग्रञ्चमे श्रेयश्मे वस्यश्मे यशश्मे भगश्मे द्रविणञ्चमे यन्दाचमे धर्ताचमे क्षेमश्मे दुर्दिश्मे विष्णञ्चमे महाश्मे संविच्चमे ज्ञातञ्चमे सूक्ष्मे प्रसूक्ष्मे सीरञ्चमे नैश्यमर्दञ्चमे अमृतञ्चमे क्षञ्चमे नामयच्मे जीवादुष्मे दीर्घायुक्पञ्चमे अमित्रञ्चमे भयञ्चमे सुगञ्चमे शयनञ्चमे सुषाचमे सुदिनञ्चमे ॐ स्वप्नाधिकरणे सर्वं निष्वामया पुनः आसूर्यमन्यान् स्वावयञ्जोषञ्जात् क्रियादहम् अजगरो नाम सर्पः सर्पिरविशो महान् तस्य सर्पात् सिन्धवस्तस्य गाधमशीमहि कालिगो नाम सर्पो नमनागसहस्राभणः यमुनकदेहतो जातो ओजोरारायणवाहनः यदि कालिकदूतस्य यदि कालिकाद्भयात् जन्मभूमिविक्रान्तो निर्विशो याति कालिकः आयाहीन्द्रपतिभिर्यज्ञविमन्नो भागधेयं जुयस्व तृप्ताञ्जोर्वादुरस्येव योषा भागस्य वैदुष्वदेवी मुपामीव यस्करं बलवन्तं प्रभुत्वं तमेव राज्याधिपतिर्बभूव सङ्गीर्त्यनागास्तुपतिर्नानां सुमङ्गल्यं सुदं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविशौच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्प नमोऽस्तु ते नमोऽस्तु सर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे ये द्वितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सुयुधकृदन्तेभ्यः सर्पेभ्यो नमः यायिषभो यादुधानाना ये वा वनस्पतिमृणो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः ॐ स्वप्नाधिकरणे सर्वं निष्वामया पुनः आसूर्यमन्यान् स्वावयञ्जोषिञ्जात् क्रियादहम् अजगरो नाम सर्पः सर्पिरविशो महान् तस्य सर्पात् सिन्धवस्तस्य गाधमशीमहि कालिको नाम सर्पो नवनागसहस्रभनः यमुनकदेहतो जातो ओजोरारायण
वाहनः कालिकात्भयात् जन्मभूमिविक्रान्तो निर्विशो यादिकालिकः आयाहेन्द्रपतिभिर्लेदेभिर्यज्ञविमन्नो भागधेयं यस्व चुक्तान्योर्मातुलस्येव योषा भागस्येव दुष्वसेवीं वाणीव यस्करं बलवन्तं प्रभुत्वं तमेव राज्यादि पतिर्बभूव सङ्गीर्तिनागास्वपतिर्ननानां सुमङ्गल्यं सुदं दीर्घमायुः कर्कोटकोणामदर्पो यो दृष्टिः विशौच्यते तस्य दर्पस्य दर्पत्वं तस्मै सर्प नमोऽस्तु ते नमो अस्तु दर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे ये द्वितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु तेषामप्सु यदकृदन्तेभ्यः सर्पेभ्यो नमः या ईशभो यातु दानाना ये वा वनस्पतिः मृणो ये वा वनेषु चेरतेभ्यः सर्पेभ्यो नमः ओम नमो अस्तु सर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे ये द्वितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सुकृदन्तेभ्यः सर्पेभ्यो नमः ओम निगुष्वैरसमायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतसिगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो ओम निगुष्वैरसमायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतसिगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो ओम निगुष्वैरसमायुधैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राष्टिवसनः आयुष्येदसिगद्रुगः संवत्सरो विषुवर्णैः नित्यास्तेन जरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो ओम शांति शांति शांतिः ओम सहस्रयुगशा पुरुषः सहस्राक्ष सहस्रवाच भूमि विश्वदोर्ध्वा अत्यरिष्टद्यां गुणमुषे वेदगुणधर्मो यद्बोधये च भव्यमो उदामृतस्येषानायतन्नेनादिरोहति एतावानस्य महिमातो ज्यायाविश्वपुरुषः विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्धो वेदपुरुषः पादोऽस्या भवात् पुनः ततो विश्वमिक्रामदुदाशनाशनेभिः तस्मात् विराजायता विराजोऽधिपुरुषः स जातोऽत्यरिक्षता पश्चात् भूमिमुतो गृहाय पुरुषेण अभिषा देवादिमुदन्वरवृन्दोऽस्याधिराज्यं ग्रीष्मैत्मशरद्धवीरत्रास्यासन्ददयः त्रिसप्तमिदकृताः देवायज्ञं तन्बाणाः पत्न्यं पुरुषं पुरुषं दैयज्ञं बलिषे प्रोक्षणो पुरुषं जातमकृतः तेन देवा अयन्दासाध्यानशयशेदस्मादिज्ञाचरोधात्मृतमुजराज्यम् अशोकस्ताविषक्रेवादिव्यान्वारण्यानुग्राम्याश्रियदस्मादिज्ञाचरोधः अजस्सामानिज्ञेशनागुंजयज्ञेरस्मादिस्मादश्वाजायन्दा एकेजो भयादधागावो अजिज्ञेरस्मादुस्माजाता अजावयः यत्पुरुषं यततो विदधागरगवेनो गङ्गमस्यो बाहु कावूरुपादा उच्येते ब्राह्मणो सिमुखमासीत् बाहुरादिन्यकृतः पूर्वदस्य वैश्याभ्यागो रुद्रो जायता चन्द्रमा मनसो जातः चक्षुः सूर्यो जायता मुखाद्रश्चाग्निश्च प्राणाद्वायुः जायता नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तताभ्यां भूमिर्दिशस्पुत्राद् तथा लोकागमगद्वैनरेदाहमेदं पुरुषं महान्तमो आदित्यवर्णं नमस्वारे सर्वाणि रूपाणि नामानि कृत्वा अभिवदन्यदास्ते धारापुरस्तादिमुदाधार चक्रप्रविद्वानदेशदस्नादमेवं विद्वानमूर्ते भवति नान्यं पन्थायेन विद्येज्ञेन इज्ञेन्द्रदेवाः तानि धर्माणि प्रथमान्यासङ्गदेहानागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विद्येयङ्गां श्वं पुरुषाणम् अश्वपूर्वां दक्षिणादक्षिणीं श्रियं देवीं वक्पय श्रीर्मादेवेषुदां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां दुरन्तीं तप्तां निर्पयन्तीं पद्मेस्तां पद्मवर्णान्तां वक्पय श्रियं चन्द्रां प्रभातां यशसा दुरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमां प्रपद्ये लक्ष्मीर्वेण श्रुतां त्वां वृणे आदित्यवर्णे वसोधिजातो वनस्पतिस्तवो वृक्षोदविदः तस्य फलानि दधानुदन्तुमायान्तरायाश्वाह्य अलक्ष्मीः उभयित्वान् देवसखाख्येद्देशमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रे सिङ्गीर्तिवृत्तिं दातु मे क्षिप्यवासामलान्यष्टां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णदने गुणात् गन्धर्वारां दुरादर्शान्नित्यपुष्पाङ्गरीषिणीः ईश्वरीं सर्वभूतानां तान्वपय श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनदग्नमागोदिमाजसद्गमशीमहि पशूनां रूपमन्नस्मै श्रेष्ठैरायशः
अर्दनेन प्रजाभूतामयि सम्भवकर्ता श्रीं वासै मे कुले मातरं पद्मालिनीम् आवासयन्तु स्निग्धान् शुक्ले तव समे गृहे निजदेवे मातरं श्रीं वासै मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्राय कलिनीं विष्णुपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रबोधन्नावो दास्योश्वान् इन्द्रियं गुरुजानहम् ओम यश्य प्रेदो भूत्वा जुह्यादाज्यमन्वः श्रियः पञ्चदयः चन्द्र श्रीकामः सततं च वेद आनन्दः कर्तमः शिवचिक्लैदैर्विष्णुताः विजयस्ते प्रियपुत्रा श्रीं श्रीदेव देवता पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे त्वमां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यमस्य श्वाजाविगोरधं प्रजानां भवसि माता आयुष्मन्तं करोत्मान् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रीमेश्वरीं चन्द्रसूर्याग्निधर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं विपदो वृत्रः सोमं धनस्य सोमिनो मह्यन्ददातु सोमिनि न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्सदा वर्षन्तु देवी भावरिदेवोऽभ्यस्य विद्युतः रोहन्तु सर्वबीजान्यो ब्रह्मद्विषोदहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायुधाक्षि विश्वप्रिये विष्णुमनोनुकूले पद्पादपद्ममयि सन्निधत्स्व यासा पद्मासनस्था विपुलगणितले पद्मवक्त्रायुधाक्षि गम्भीरा वर्तनाभिस्तनभरणमिता शुक्रवस्तुवक्त्रीया लक्ष्मीर्दिव्यैर्गजेन्द्रियैर्मणिगणहृदये स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूततमस्तदेवोनितां लौकिकदीपाङ्कुरान् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नां सर्वदा वराङ्कुशौ भाषमभेदिमुद्रां गरे वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते महादेव्ये च विद्महे विष्णुपत्न्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ओम जातवेदसे सुनवाम सोमवराति यतुमिदहादिवेदः सनः परुषद दुर्गानि विश्वानावेव सिन्धुं दुरितातिग्निः तामग्निवर्णां तपसा ज्वलन्तीं वै रोचनीं कर्मफले सुष्ठां दुर्गां देवीं शरणमहं प्रपद्ये सुधरसिधरसे नमः अग्ने त्वं पालयानभ्योऽस्मान् स्वस्तिभिर्तु दुर्गानि विश्वा पूष्यपुत्रे बहुलान उर्वी भवाद्लोकाय तनयाय शय्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुं ननावादुरितातिपरिषि अग्ने अग्निवन्मनसा गुणानोऽस्माकं बोध्यविधातनूनां कृतराजितगुं सह मानमुग्रमग्निगुंहो वेमवरमाचतस्ताद् सनः परुषद दुर्गानि विश्वाक्षामद्देव अतिदुरितातिग्निः रत्नोषकमेभ्यो अध्वरेषु नाथो दानव्यच्युतत्सि स्वाञ्चाग्नेतरवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोपेर्जुष्टमयजो निषिक्कुन्दवे विष्णुर्दसञ्चरेम नागस्य वृष्णमपि सम्मसानो वैष्णवीं लोकयमादयन्तां कार्त्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ कार्त्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओम यस्ते मन्यो विदग्वज्रसायिकसः ओजः पुष्यति विश्वमानशको साख्यामदास्मारयन्द्वया व्यासास्पदेन सा साधास्पदा मन्युरिन्द्रो मन्युरेवासदेवो मन्युधो रावृणो जातवेदाः मन्युं विषकीलते मानुषीर्याः पाहिनो मन्यो तपसा सुजोषाः अभिः मन्यो तपसस्त्रीयान् तपसाविदा विजयशत्रूणो अमित्रः वृत्रः दस्वाद विश्वावसून्याभरात्मन्नः मन्यो विभोः जया स्वयंभूर्भामो अभिमादिशाः विश्वयनिसोरिसाः मानस्मास्वयप्रदनासुदेः भागस्तन्नपुरे एदोस्मिदोक्तृत्वा आदुर्यस्य प्रियतः नन्द्वा मन्यो कुरुजीलां स्वादोनुर्वरदेयाः इमेः अयन्दे स्मे वाङ्कृदेशेन सौरेष्टदाय मन्यो चिन्नविमामावुरुस्वानाः वदस्यो ओनुदवो ओद्यापेः अभिप्रेः दक्षिणतो भवामेधाः वृत्राणि जिह्वावपुरी जोमिते धर्ममध्वोग्रमुभावुभां शुक्रधामाविभाव त्वया मन्यो सरधमारुजन्तो वर्षमानासो दृशितामृत्वा दिग्मेशभाविदा संशयाः नाभिप्रयन्तु नरो अग्निरूपाः अग्निरुमन्यो द्विजसहस्रदेना निर्नस्तवरे उदये हत्मायत्रोणिवयस्वेदो जोमिमानो विमृधो नदस्व सहस्वमन्यो अभिमात्मस्मेरुजन्मृणन्द्रमृणन्द्रे यतोणो उग्रन्देवादो अन्वारुद्रेव शिवशन्नैसेकलित्वम् एको बहुनामसि मन्यपीडितो विषं विषंयुधये संशयाधे अकृतरुत्वया व्यावङ्गिमन्दं घोषं विजयाय कृण्महे विजयेशगुरुन्द्र इवानव प्रभो
अधिपा भवेह प्रियन्ते नाम सवरे गुणीं सविद्भागं संयदा अभूता अभूतदावत्रसायकसो विभर्ष्य विबोधोत्तरं कृत्वा अनुमन्यो सामेद्ये धीमहाधनस्य पुरोहितं सृजे संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वर्णश्रम्यो भियं ददानावदयेषत्रवक्पराजिदासो अपरिणयन्तां धन्मनागा धन्मना चिञ्जयेम धन्मना दीवरासमदो जयेम धनुषत्रोरपगारुं धन्मना सर्वाः प्रदिशो जयेम शान्ता पृथिवीशोऽन्तरिक्षं योर्नो देव्यभयन्नोऽस्तु शिवादिश प्रतिशो न आपो विश्वदपरिपान्तु सर्वदशान्तिशान्तिशान्तिः आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् सूर्यपुत्र्यै च विद्महे हनुमत्मत्यै च धीमहि तन्नः सुवर्चला प्रचोदयात् ॐ शान्तिशान्तिशान्तिः ॐ शान्तिशान्तिशान्तिः ॐ निवृश्वैरसमायुतैः कालैरहरित्वमापन्नैः इन्द्राय हिताश्रयको अग्निर्विभ्राष्टिमस्मः वायुश्वेतसिगन्धृगः संवत्सरो विशुवर्णैः नित्यास्तेन शरास्तवा सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यो ओम वामदेवाय नमः स्नानं समर्पयामि। ओम हिरण्याभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु साम्राज्यपट्टाभिषेकोऽस्तु श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः। श्रीसाङ्गसपरिवार उमामहेश्वरस्वामिने नमो नमः। द्वादशस्ना वामदेवाय नमः स्नानं समर्पयामि। ज्येष्ठाय नमः वस्त्रयुग्मं समर्पयामि। श्रेष्ठाय नमः उपवेदं समर्पयामि। रुद्राय नमः आभरणं समर्पयामि। कालाय महागन्धां धारयामि। कलविकरणाय नमः धवलाक्षतां समर्पयामि। बलविकरणाय दुर्योधनं समर्पयामि। बलाय नमः। ओम त्रिपुरं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्र्यजन्मपापसंहारं एकविल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्चाच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि। एकविल्वं शिवार्पणं दिण्डिकोशासनाय ओम निधनपदये नमः। ओम निधनपदान्तिकाय नमः। ओम ऊर्ध्वाय नमः। ओम ऊर्ध्वलिङ्गाय नमः। ओम हिरण्याय नमः। ओम हिरण्यलिंगाय नमः। ओम सुवर्णाय नमः। ओम सुवर्णलिंगाय नमः। ओम दिव्याय नमः। ओम दिव्यलिंगाय नमः। ओम भवाय नमः। ओम भवलिंगाय नमः। ओम शर्वाय नमः। ओम शर्वलिंगाय नमः। ओम शिवाय नमः। ओम शिवलिंगाय नमः। ओम ज्वलाय नमः। ओम ज्वललिंगाय नमः। ओम आत्माय नमः। ओम आत्मलिंगाय नमः। ओम परमाय नमः। ओम परमलिंगाय नमः। ओम एतच्छोमस्य सूर्यस्य सर्वलिंगस्थापयति पानिमन्त्रं पवित्रम्। ओम शिवाय नमः। ओम महेश्वराय नमः। ओम शम्भवे नमः। ओम विनागिने नमः। ओम शशिशेखराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम कवर्धने नमः। ओम नीलोहिताय नमः। शंकराय नमः। ओम शूलपाणिने नमः। खड्वाङ्गिने नमः। विष्णुवल्लभाय नमः। श्रीविष्णाय नमः। अंबिकानाथाय नमः। श्रीकण्ठाय नमः। भक्तवत्सलाय नमः। माय नमः। शर्वाय नमः। त्रिलोकेशाय नमः। श्रीकण्ठाय नमः। शिवाप्रियाय नमः। उग्राय नमः। कपालिने नमः। कामालये नमः। अंधकासुरसूदाय नमः। गंगाधराय नमः। ललाटाक्षाय नमः। कालकालाय नमः। कृपानिधये नमः। भीमाय नमः। परिव्यस्ताय नमः। मृगपानये नमः। जटाधराय नमः। कैलासवासिने नमः। कवचने नमः। कठोराय नमः। त्रिपुरान्तकाय नमः। वृषाङ्गाय नमः। वृषभारूढाय नमः। भस्मोद्धूलितविग्रहाय नमः। सामप्रियाय नमः। स्मरमयाय नमः। त्रिमूर्तये नमः। नैश्वराय नमः। सर्वज्ञाय नमः। सोमसूर्याग्निलोचनाय नमः। विजय नमः। यज्ञमयाय नमः। सोमाय नमः। पंचवक्त्राय नमः। सदाशिवाय नमः। विश्वेश्वराय नमः। वीरभद्राय नमः। गिरिनाथाय नमः। प्रजापतये नमः। हिरण्यहृदये नमः। दुर्धर्षाय नमः। गिरीशाय नमः। गिरीशाय नमः। नखाय नमः। भुजङ्गभूषणाय नमः। गिरिधन्वने नमः। गिरिप्रियाय नमः। कृतिवासुदेवाय नमः। पुरारातये नमः। भगवते नमः। कर्मधाधिपाय नमः। मृत्युञ्जयाय नमः। सूक्ष्मधर्मे नमः। व्याप्ने नमः। जगद्गुरवे नमः। व्योमकेशाय नमः। महासेनजनकाय नमः। चारुविक्रमाय नमः। रुद्राय नमः। भूतपतये नमः। स्थानवे नमः। निर्बुद्धियाय नमः। दिगम्बराय नमः।
अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः बुद्धविग्रहाय नमः शाश्वताय नमः अखण्डपरशये नमः नमः पाशविमोचकाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः व्ययाय नमः पूजदन्तविदे नमः विग्रहाय नमः दक्षाध्वरहराय नमः हराय नमः भगनेत्रविदे नमः विग्रहाय नमः दक्षाध्वरहराय नमः हराय नमः भगनेत्रविदे नमः आनन्दाय आधारकाय नमः परमेश्वराय नमो नमः ओम निधनपदये नमः निधनपदान्तिकाय नमः ओम ऊर्ध्वाय नमः ओम ऊर्ध्वलिङ्गाय नमः ओम हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः ओम दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः ओम शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः ओम आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः यत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पानिमन्त्रं पवित्रम् ओम शिवाय नमः महे ओम शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य उदयं विष्णुः विष्णुवश्वदयं शिवाय तथा शिवयो विष्णुः एवं विष्णुमयि शिवादां दृढमिष्यामि धामे स्वस्तिराशि नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः ओम नमः शिवाय बलाय नमः धूपमाघ्रापयामि ओम बलविकरणाय नमः नानाविध पुष्पाणि समर्पयामि नानाविध परिमलपत्रपुष्पाक्षतपूजाणीं समर्पयामि धूपमाघ्रापयामि नानाविध परिमलपत्रपुष्पाक्षतपूजाणीं समर्पयामि धूपमाघ्रापयामि ओम निधनपदये नमः निधनपदान्तिकाय नमः मूर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ओम हिरण्याय नमः ओम हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः ओम दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः ओम शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः ओम आत्माय नमः ओम आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः तत्सर्वस्य सूर्यस्य सर्वलिङ्गं स्थापयति पानिमन्त्रं पवित्रं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं जन्मपापसंहारम् एकबिल्वं शिवार्पणं दशाखेर्बिल्वपत्रैश्च अच्छित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् अण्डिकोटसहस्राणि बहुप्राणानि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् ओम निधनपदये नमः ओम निधनपदान्तिकाय नमः ओम ऊर्ध्वाय नमः ओम ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः ओम हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः ओम दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः ओम शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः ओम आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः तत्सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम् ओम नानाविध बलाय नमः नानाविध परिमलपत्रपुष्पाक्षतपूजाणीं समर्पयामि धूपमाघ्रापयामि ओम बलाय नमः धूपमाघ्रापयामि ओम मनस्पत्युद्भवे दिव्ये नानागन्धैः सुधीतः गृहे सर्वदेवानां धूपोऽयं यदां श्रीसाङ्गपरिवारं मा महेश्वरस्वामिने नमो नमः धूपमाघ्रापयामि साक्षात् स्थापितप्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि अथ नैवेद्यं निवेदयामि नैवेद्यं निवेदयामि ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्येन पर्जन्यामि ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अर्धं त्वा सत्येन पर्जन्यामि अमृतमस्तु अमृतोपस्तृणसाङ्गतपरिवार उमामहेश्वरस्वामिने नमो नमः यथाभागं तद्यस्कालं नमो नारिकेलजगद्गुरुवरनिवेदनं निवेदयामि ओम प्राणाय स्वाहा ओम उपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा ओम सद्योजातमुखाय स्वाहा ओम वामदेवमुखाय स्वाहा ओम ईशानमुखाय स्वाहा ओम अघोरमुखाय स्वाहा ओम तत्पुरुषमुखाय स्वाहा ओम ईशानमुखाय स्वाहा मध्ये मध्ये उदकपानीं समर्पयामि मृताभिधानं स्वीकृत्य प्रक्षालयामि शुद्धाचमनीयं समर्पयामि मनोन्मनाय महाताम्बूलं समर्पयामि
नोन्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धाचमनीयं समर्पयामि धनीराजनं दर्शयामि घोरेभ्यः धनीराजनं दर्शयामि ओम घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य यामुखे दयामासगुं सृजामसि मनोहिंसि चादवेदोगाश्वम्बुरुजं जगतो अभिभ्रग्न आगहि श्रियामा परिपादय कर्पूरानन्दमङ्गलदिव्यनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि हरा हर नमः पार्वतीपतये हर हर महादेव हर अथा मन्त्रपुष्पम् ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनादि भवे भवस्मां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो देवतिर्ब्रह्म शिवो मे अस्वा शिवोम् ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवदये अम्बिकावदये उमावदये पशुपदये नमो नमः ॐ ज्ञानिनामविजेतांसि देवी भगवती सा बलादाकृष्यमोहाय महामाया प्रयच्छति दुर्गे स्मृता हरस्भीतिमशेषयन्तो स्वस्थैः स्मृता मतिमतीव शुभानुदासी दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय दयादयिता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्त्यहरे देवी नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते रोगानशेषानभंसि दुष्टारुष्टादुगामान् सकलानभीष्टान् त्वामाश्रितानां नरिपन्नराणां त्वामाश्रिता ह्याश्रयितां प्रयान्ति सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं यो वेदादौ स्वरः प्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतिरेणस्य परस्महेश्वरः श्रीसाङ्गसपरिवारमाहेश्वरस्वामिने नमो नमः तवादारविन्दयोः वेदोक्तं दिवसवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर रक्ष परमेश्वरी आत्मप्रदक्षिणमस्कारान् समर्पयामि पुनः पूजां च करिष्ये चन्द्रमाच्छादयामि चामराभ्यां वेदयां कृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि श्वानारोहयामि गजानारोहयामि सिंहानारोहयामि वृषभानारोहयामि समस्तराजोपचार देवोपचार भक्तिोपचार शक्तिोपचार मंत्रोपचार तंत्रोपचार पूजां समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वराय पूजितं मया देव परिपूर्णतस्तुते आवाहनं न जानामि विसर्जनं पूजां जीव न जानामि क्षम्यतां परमेश्वर ओं भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपते देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महादेव देवाय भवस्य देवस्य नमः शिवस्य देवस्य नमः ईशानस्य देवस्य नमः पशुपते देवस्य नमः रुद्रस्य देवस्य नमः उग्रस्य देवस्य नमः भीमस्य देवस्य नमः महादेव देवस्य नमो नमः भवन देवं दर्पयामि शर्वं देवं दर्पयामि ईशानं देवं दर्पयामि शिवदेवं देवं दर्पयामि रुद्रं देवं दर्पयामि उग्रं देवं दर्पयामि भीमं देवं दर्पयामि महां देवं दर्पयामि भवस्य देवस्य दर्पयामि शर्वस्य देवस्य दर्पयामि ईशानस्य देवस्य दर्पयामि पशुपते देवस्य दर्पयामि रुद्रस्य देवस्य दर्पयामि उग्रस्य देवस्य दर्पयामि भीमस्य देवस्य दर्पयामि महादेव देवस्य दर्पयामि दर्पयामि नधादेवः ओमघोरे ओम तत्पुरुषाय नमः महादेवाय देवी तन्नो प्रचोदयात् पुरुषाय नमः महादेवाय देवी तन्नो प्रचोदयात् पुरुषाय नमः महादेवाय देवी तन्नो प्रचोदयात् पुरुषाय नमः महादेवाय धीमहि तन्नो प्रचोदयात् ओमाशा आस्ते यजमानसो आदिराशा आस्ते रुद्रयास्माशा आस्ते दादनश्यामाशा आस्ते उत्तरान्देवैत्यामाशा आस्ते भूयो हविष्कर्णमाशा आस्ते दिव्यन्धामाशा आस्ते विश्वम्प्रियमाशा आस्ते यदनेन हविषाशा आस्ते दस्मै देवालसन्तां दग्निर्देवो देवेभ्यो वनदे वयमग्नेर्मानुषा इष्टं च वीरं च उभयजनवद्यावापुरुषेयं हेगदेवामस्वीरं च नमो देवेभ्यः श्रीसाङ्गसपरिवारब्रह्महेश्वरस्वामिने नमो नमः श्रीसाङ्गसपरिवारब्रह्महेश्वरस्वामिने नमो नमः छत्रमाच्छादयामि चामराभ्यां विजयां नृत्यं दर्शयामि
गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि वृषभानारोहयामि समस्तराजोपचार देवोपचार भक्तिोपचार शक्तिोपचार मंत्रोपचार तंत्रोपचार पूजां षोडशोपचार पूजां समर्पयामि यस्य स्मृत्यासनामोक्त्यादो पूजा क्रियादेशो न्यूनं सम्पूर्णतायादियोगदेवचितमन्त्रेन्द्रियाहीन भक्तेन परमेश्वरा परमेश्वरी यत्पूजितं मया देवी मया देवा परिपूर्णवस्ते अनेन महान्यासपूर्वक सर्पसूक्तविधानपूर्वक सद्योजादिविधानपूर्वक सप्तसूक्त विशेषणपूर्वक श्रीरुक्त विशेषणेन भगवान् सर्वात्मका श्रीमहेश्वर स्वामदेवता फलं श्रीपरमेश्वरार्पणमस्तु। ओं करचरणकृतं वा कर्मवाक्कायजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेव क्षमस्व। जय जय गुरुनाथे श्रीमहादेव शम्भो सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्माभिर्दिशावहै। ओं शान्तिः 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 सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै।